Now we have a surprise for you. போன வாட்டி நம்ம கத்துண்ட அந்த 5 ஸ்லோகத்தையும் திரும்பி ஒரு வாட்டி ரீகேப் பண்ணுவோமா? கண்டிப்பா அம்மா. Let's start. Okay. सदा बालरूपाभि विघ्नात्रिहन्त्री महातन्ति वक्त्राभि पञ्चास्य मान्या विधीन्द्रादिमृग्या गणेशाभिधामे विदत्तां श्रियं काभि कल्याणमूर्तिः न जानामि सप्तं न जानामि चार्तं न जानामि पद्यं न जानामि गद्यं चिदेका षडास्या हृदित्योदधे मे मुखानि सरन्ते गिरश्चाभिचित्रम् मयूरादिरूढं महावाक्यगूढं मनोहारि देहं महच्चित्तगेहं महीदेवदेवं महावेदभावं महादेवबालं भजे लोकपालम् यदा सन्निधानं गदामानवामे भवाम्बोधिभारं गतास्ते तदैव इति व्यञ्जयन् सिन्धुतीरे यास्ते तमीडे पवित्रं पराशक्तिपुत्रम् यदाप्ते स्तरङ्गालयं यान्ति तुङ्गाः तदैवापदः सन्निधौ सेवतामे इति वोर्मि भङ्क्ति नृणां दर्शयन्तम् सदा भावये कृत् सरोजे गुहं तम्. Very good. Thank you, Amma.